वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। नारायण नमस्कृत्यं नरं चैव नरोत्तमं देवी सरस्वती व्यासो ततो जयमुद्यते ब्रह्मणे नमः विष्णवे नमः। જેને પાણીનો શાંતાકારં ભુજગશયनं પદ્મનાભં સુરેશં વિશ્વાધારં ગગનસદૃશં મેઘવર્ણं શુભાંગં લક્ષ્મીકાન્तं કમલનયनं યોગીભીર્ધ્યાનગમ્યં વંદે વિષ્ણું ભવભયહરં સર્વલોકૈકનાથં અહો દેવી મહાદેવી સંધે વિદ્યે સરસ્વતી અજરે અમરે ચૈવ બ્રહ્મયોને નમોસ્તુતે સંધે દેવી નમોસ્તુતે સંધે દેવી નમોસ્તુતે સંધે દેવી નમોસ્તુતે સંધે દેવી નમોસ્તુતે દેવી ત્વં પ્રાકૃતચિત્તં પાપાક્રાંતમભૂન્મમ દેવી ત્વં પ્રાકૃતચિત્તં પાપાક્રાંતમભૂન્મમ તન્નિસ્સારય ચિત્તાન મે પાપં હું ફટ્ નમોસ્તુતે દીપ્તા સૂક્ષ્મા જયા ભદ્રા વિભૂતિર્વિમલા તથા અમોઘા વિદ્યુતા ચેતિ મધ્યે શ્રી સર્વતોમુખી નમસ્તે દેવદેવેશિ સર્વતૃપ્તિકરે પરે અમૃતાનંદમયી સંધે દેવી તસ્યૈ નમો નમઃ સંધે દેવી નમોસ્તુતે સંધે દેવી નમોસ્તુતે સંધે દેવી નમોસ્તુતે સંધે દેવી નમોસ્તુતે
गुह्याति गुह्यं भोक्तृत्वं सन्धे सरस्वती मुदे गुह्याति गुह्यं भोक्तृत्वं सन्धे सरस्वती मुदे अजरे अमरे मातः त्राहि मां भवसागरात् अपराधसहस्राणि त्वसत्कर्मशतानि च मत्तो जातानि सन्धे त्वं क्षमस्व परमेश्वरि संध्यादात्री च भोक्त्री च देवी सर्वमिदं जगत् सरस्वती प्रकृतिधात्री सन्धे देवी नमोऽस्तु ते सन्धे देवी नमोऽस्तु ते सन्धे देवी नमोऽस्तु ते आत्मरूपज्ञातुं प्राप्तुं ज्ञानं निष्कल्मषमृतं सन्ध्यास्तोत्रं पठेन् नित्यं જળમાન પુરુષમાન બૈરામાં ઇદમ જલમ તસ્મે સદાય નમઃ. હવે આપણે જેની પાછળ કરી હતી છોકરાનું નામ શું? અભિભાઈ. હવે અભિભાઈનું નામ લઈને 3 વખત પાણી મૂકવાનું છે. અભિ ઇદમ જલમ તસ્મે સદાય નમઃ. ઇદમ જલમ તસ્મે સદાય નમઃ. ઇદમ જલમ તસ્મે સદાય નમઃ. હવે પિતૃ ભગીની અને તમારા કોઈ ફેબા ગુજરી ગયા હોય, મનીષભાઈના કોઈ ફેબા ગુજરી ગયા હોય. वृद्धां सरस्वतीं कृष्णां पीतवस्त्रां चतुर्भुजां शङ्खचक्रगदा पद्महस्तां गरुडवाहिनीं सामवेदकृतोत्सङ्गां वनमाला विभूषितां वैष्णवीं विष्णुदैवत्यां विष्णुलोकनिवासिनीं आवाहयाम्यहं देवीं मायान्तीं विष्णुमण्डलात् आगच्छ वरदे देवी अक्षरे विष्णुवादिनि भारति छन्दसां मातः विष्णुयोने नमोऽस्तु ते। शुक्लां ब्रह्मविचारसार परमां आद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीम् अभयदां जाड्यान्धकारापहां हस्ते स्फाटिकमालिकां च ददति पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम्। शारदा शारदाम्भोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं सन्निधिं क्रियात् सरस्वतीं च तां नौमि वागधिष्ठातृदेवतां देवत्वं प्रतिपद्यन्ते यदनुग्रहतो जनाः पातु नो निकषग्रावा मतिहेम्नः सरस्वती प्राज्ञेतर परिच्छेदं
वचसैव करोति या लक्ष्मीर्मेधाधरा पुष्टिः गौरी तुष्टिः प्रभाधृतिः एताभिः पाहि तनुभिः अष्टाभिर्मां सरस्वती सरस्वती महाभागे विद्ये कमललोचने विद्यारूपे विशालाक्षि विद्यां देहि नमोऽस्तु ते। આપના ઉપરથી જે તમારી માથે પાણી ચડે બધાય જીતેશભાઈ ભગવાના રે રીના દેવા ॐ भूः ॐ भुवः ॐ स्वः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। हरि विष्णवे नमः नमः पार्वती पतये ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात्। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात्। ॐ देव्यै ब्रह्माण्यै विद्महे महाशक्त्यै च धीमहि तन्नो देवी प्रचोदयात्। ॐ तत्पुरुषाय विद्महे स्वर्णपक्षाय धीमहि तन्नो गरुड प्रचोदयात्। ॐ परमहंसाय विद्महे महत्तत्त्वाय धीमहि तन्नो हंस प्रचोदयात्। સરસ્વતી આરતી સમર્પયામિ. જો માતાને આરતી આપી દો.
ડાબા હાથમાં રાખી જમણા હાથે રાખો. હા. ડાબા હાથમાં હાલો. सर्वाभ्युदयकामोऽथ भूतानां हितकाम्यया तदा वै भगवान् ब्रह्मा दीपदानमकल्पयत् शुभं करोतु कल्याणं शुभं करोतु कल्याणम् शुभं करोतु कल्याणं शुभं करोतु प्रार्थयामास गोविन्दं वरमेकमनामयम् प्रार्थयामास गोविन्दं वरमेकमनामयम् यावत् कलियुगं तिष्ठेत् तावत् दीपोऽभिवर्धतु दीपज्योति परब्रह्म दीपज्योतिर्जनार्दनः दीपो हरतु मे पापं सन्ध्यादीपनमोऽस्तु ते शुभं करोतु कल्याणं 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 शुभं विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णोरतुलां तेजसः प्रभु सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता त्वमेव सन्ध्या सावित्री त्वं देवी जननी परा त्वयैतद्धार्यते विश्व
विश्वं त्वयैतत्सृज्यते जगत् त्वयैतत् पाल्यते देवी त्वमत्स्यन्ते च सर्वदा महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महासुरी प्रकृतिस्त्वं च सर्वस्य गुणत्रयविभावरी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा सौम्या सौम्यतरा शेष सौम्येभ्यस्त्वति सुन्दरी परापराणां परमा त्वमेव परमेश्वरी परापराणां परमा त्वमेव परमेश्वरी त्वमेव परमेश्वरी त्वमेव परमेश्वरी देवी अर्पण करोतु હવે બધાએ બોલવાનું છે વિદ્યા બુદ્ધિ ધન ઐશ્વર્ય પુત્ર પૌત્રાદિક સંપદ પુષ્પાંજલિ દેહી મે વાંછિતામ આપે હે ભગવાન હે નારાયણ હે વિષ્ણુ પરમાત્મા હે ભાગીરથી ગંગા સંપત્તિ આપજો चरण कमलेषु मंत्र पुष्पांजलि समर्पया भूत्यात्मनाभा प्रकृते स्वभावा घोररूपे महारावे सर्वशत्रुभयङ्करी भक्तेभ्यो वरदे देवी सन्ध्ये काली नमोऽस्तु ते सुरासुरार्चिते देवी सिद्धगन्धर्वसेविते जाड्यपापहरे देवी सन्ध्ये काली नमोऽस्तु ते
तं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढाः ते जन्म जन्मसु भवन्ति नरादरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो सरोजपूजा नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके कैलासशैलभुवने त्रिजगज्जनित्री गौरी निवेक्ष कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवाः प्रदोषसमये न भजन्ति सर्वे गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च येऽन्ये त्रिलोकनिलयाः सह भूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः विधिने च
દેવતા બ્લોડમાં હા 55 પધાય બે પાણી રેડી ચાલ્યો